व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतवृषदैरंशभिः प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः दोर्भिर्युक्ता चतुर्भिः स्फटिकमणिमयी मक्षमाला दधाना हस्ते नैकेन पद्मं सितमपि शुकं पुस्तकं चापरेण भासा कुन्देन्दुशङ्खस्फटिकमणिनिभं भासमाना समाना सा मे वाग्देवतेयं निवसतु वदने सर्वदा सुप्रसन्ना। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्यव्याख्याने। ऊकालोज्झ्रस्वदीर्घप्लुतः इति सूत्रस्य व्याख्यानं साम्प्रतं महाभाष्यस्थं प्रचलति। एतस्मिन् प्रसंगे तत्र एकमात्रिकस्य ह्रस्वसंज्ञा द्विमात्रिकस्य दीर्घसंज्ञा त्रिमात्रिकस्य प्लुसंज्ञा इति अयं सिद्धान्तः स्थापितः। तत्र ह्रस्वस्य अर्थात् एकमात्रिकस्य दीर्घादयः संज्ञाः न भवन्ति, दीर्घ प्लुत इति संज्ञा न भवति। एवमेव द्विमात्रिकस्य ह्रस्वसंज्ञा प्लुतसंज्ञा त्रिमात्रिकस्य ह्रस्वसंज्ञा दीर्घसंज्ञा न भवति। तस्मिन् अयं विचारः सञ्जातः। अग्रेपि कश्चन विचारः समायाति। भवेद् व्यवस्था च प्रकृता दीर्घप्लुतयोस्तु पूर्वसंज्ञा प्रसंगः। अर्थात या व्यवस्था स्वीकृता वर्तते सा व्यवस्था भवितुमर्हति, सम्यक् प्रतिपादनं वर्तते। किन्तु दीर्घप्लुतयोस्तु पूर्वसंज्ञा प्रसंगः अर्थात द्विमात्रिकस्य त्रिमात्रिकस्य ह्रस्व इत्यपि संज्ञा भवितुमर्हति। कथं भवितुमर्हति? तत्र एतस्य वार्तिकस्य व्याख्यानं विदधन् भाष्यकारः कथयति दीर्घप्लुतयोरपि पूर्वसंज्ञा प्राप्नोति। का पूर्वसंज्ञा प्राप्नोति? ह्रस्वसंज्ञा प्राप्नोति। किं कारणम्? अणसवर्णान् गृह्णाति। अर्थात ये अच प्रत्याहार घटकाः वर्णाः सन्ति ते सर्वे अणुदिसवर्णस्य प्रत्यय इति सूत्र घटकेन अण प्रत्याहारेण सर्वे संगृहीता भवन्ति। इति कृत्वा एकमात्रिका यः अकारः इकारः उकारः ऋकारः नृकारः यश्च विधीयमानः नास्ति सः स्वकीयान् सवर्णान् अपि ग्रहीष्यति। उकालोज्झ्रस्व दीर्घप्लुतः इत्यत्रापि यः एकमात्रिकः अच अकारः वर्तते, इकारो वा वर्तते, उकारो वा वर्तते, ऋकारो वा वर्तते, लिकारो वा वर्तते, ते स्वसवर्णान् ग्रहीष्यन्ति। तेन यथा एकमात्रिकस्य ह्रस्वसंज्ञा भवति तथैव द्विमात्रिकस्य त्रिमात्रिकस्यापि ह्रस्वसंज्ञा भवितुमर्हेत् इति तात्पर्यं भगवता भाष्यकारस्य वर्तते। अत्र उकारः अणत्वात् द्विमात्रिक त्रिमात्रिको स्वरूपस्य च ग्राहकः अतः ह्रस्वसंज्ञत्वेन प्राप्नोति चेदुच्यते दीर्घप्लुत संज्ञाभ्यां द्विमात्रिक त्रिमात्रो ह्रस्वसंज्ञा बाध्यते। अर्थात द्विमात्रिकस्य या दीर्घसंज्ञा भवति सा दीर्घसंज्ञा ह्रस्वं प्रबाध्य तद्दीर्घसंज्ञा भविष्यति। एवं ह्रस्वं प्रबाध्य त्रिमात्रिकस्य प्लुतिसंज्ञा भविष्यति तर्हि कश्चन दोषः नास्ति इति वक्तुं शक्यते।
किंतु आकारादेका संज्ञा इति वचनेन ज्ञायते यत् संज्ञानां समावेशः भवितुमर्हति। अर्थात एकस्यैव संज्ञाद्वयं संज्ञात्रयं भवितुमर्हति। अतएव आकडारादेका संज्ञा इति कडारा करोति ततः प्राक् एकस्य एकैव संज्ञा इति नियमनं कथं वर्तते। यतो हि एकस्य अनेकाः संज्ञाः भवितुमर्हन्ति इति कृत्वा अत्र नियमनं सञ्जातम्। अतः ह्रस्वस्य दीर्घ संज्ञा भवितुमर्हति चेत् तत्र एकस्य एकैव संज्ञा भवति कश्चन नियमः भवेन्नाम तदा तु इत्थं भवितुमर्हति यत् ह्रस्व संज्ञां प्रबाध्य अत्र दीर्घ संज्ञा द्विमात्रिकस्य भवेत्, ह्रस्व संज्ञां प्रबाध्य त्रिमात्रिकस्य पुरुष संज्ञा भवेत् इति तु नास्ति। पुरुष संज्ञापि भवति ह्रस्व संज्ञापि भवितुमर्हति। तर्हि एतस्य समाधानं कथं स्यात् चेदुच्यते दीर्घ संज्ञापि एकमात्रिकस्य त्रिमात्रिकस्य एवं प्लुत संज्ञापि एकमात्रिकस्य द्विमात्रिकस्यापि भविष्यति इति न वक्तुं शक्यते। कथं तत्र अणग इति पदेन वर्णसमाम्नाये ये पठिताः वर्णाः तेषामेव ग्रहणं भवितुमर्हति। यः द्विमात्रिकाः अकारादयः सन्ति त्रिमात्रिकाः अकारादयः सन्ति तेषाम् अणपदेन ग्रहणं न भवितुमर्हति। अयुण् इत्यादि तेषां पाठाभावात्। यतो एकमात्रिकाः एव अ इ उ ऋ एते वर्णाः पठिताः सन्ति अतः एकमात्रिकस्यैव ग्रहणं स्यात्। ते च एकमात्रिकाः वर्णाः स्वस्ववर्णान् ग्रहीष्यन्ति इति कृत्वा ह्रस्वसंज्ञा यथा एकमात्रिकस्य भवति तथैव तत्र द्विमात्रिकस्य ह्रस्वसंज्ञा भवेत्, त्रिमात्रिकस्यापि ह्रस्वसंज्ञा भवेत् इति अयं कश्चन प्रश्नः जागर्ति। तस्य समाधानं किं स्यात्। भाष्यकारः कथयति सिद्धं तु तपरनिर्देशात्। अत्र तपरनिर्देशः कर्तव्यः। सिद्धमेत कथं तपरनिर्देशः कर्तव्यः। यतो हि ऊकारो ह्रस्वदीर्घः उदूत्कालो ह्रस्वदीर्घः प्लुतः इति उक्तव्यः। उदूत्काल इति कथनेन उत् इति तत्र तपर्करणं उत् इति तत्र किं भवति तो अन्येषां संग्रहः भवति। अर्थात् उतिनेन उत् ऊत् ऊत् एवं रूपेण समेषां ग्रहणं भवति। अर्थात् एकमात्रिकस्यैव ह्रस्वसंज्ञा द्विमात्रिकस्यैव दीर्घसंज्ञा त्रिमात्रिकस्यैव प्लुतसंज्ञा इति नियमः भवेत् तपर्करणे। प्रश्नः भवति यद्येवं द्रुतायां तपर्करणे मध्यम विलंबितयो रूपसंख्यानं कालभेदात् इति वार्तिकं भवति। अर्थात् द्रुतावृत्तिः द्रुतादयः वृत्तयः भवन्ति। किं तात्पर्यं वर्तते। तत्र द्रुतावृत्तिः मध्यमावृत्तिः विलंबितावृत्तिः एवं तिस्रः एताः वृत्तयः सन्ति। तासां वृत्तीनां तत्र पृथक् पृथक् तथा प्रयोगः भवति। अभ्यासार्थे द्रुतावृत्तिः मध्या वै चिन्तने स्मृता शिष्याणाम् उपदेशार्थं वृत्तिरिष्टा विलंबिता। तो यदा वयम् अभ्यासं कुर्मः तदा वृत्त्या कुर्मः येन तस्य कंठीकरणं सम्यक् स्यात्। किन्तु यदा अर्थानुसन्धानपूर्वकं तस्य चिन्तनं भवति तदा मध्यावृत्त्याः आलम्बनं क्रियते। किन्तु यदा शिष्याणाम् उपदेशः क्रियते तस्मिन् समये विलंबिता वृत्तिः इष्यते। एवं तिस्राः वृत्तयः अत्र गृहीता भवन्ति। अत्र एवम् अस्ति यतो हि
द्रुतायां वृत्तौ यदा तस्य उच्चारणं करोति शब्दानां वक्ता तदा ब्रह्मांड संबद्धाः सामृत बिंदु श्रवणी एव तत्र सामृत बिंदु श्रावणीति योग प्रसिद्धेः यस्याः सुम्नाख्यान नाटिकायाः अनवपानीय बिंदवः स्रवन्ति तस्या एव मध्यमा वृत्तौ 12 बिंदवः स्रवन्ति विलम्बितां वृत्तौ तत्र 16 बिंदवः स्रवन्ति एवं पूर्वतः त्रयः भागाः अग्रे अधिकाः भवन्ति इति कश्चन उच्चारण विषये नियमः वर्तते। अतएव अत्र भाष्यकारः समाददाति द्रुतायां तपरकरणे मध्यम विलम्बितयोः उपसंख्यानं कर्तव्यम्। अर्थात् द्रुत वृत्तेः तपरकरणं भवति तो द्रुत वृत्ति तत्र मध्यम वृत्तेः विलम्बित वृत्तेः उभयोः अपि तत्र ग्रहणं तत्र क्रियते। एवं यदा मध्यमा वृत्तौ तपरकरणं क्रियते तदा द्रुत विलम्बित उभयोः तत्र उपसंख्यानं क्रियते। एवं विलम्बितां वृत्तौ तपरकरणे द्रुत मध्यमयोः उपसंख्यानं कर्तव्यम् इति तत्र विचारितं वर्तते। प्रश्नः भवति किं पुनः कारणं न सिद्ध्यति उच्यते कालभेदः। तत्र कालभेदः भवति। कथं भूता कालभेदः यतोहि द्रुतायां वृत्तं यथा पूर्वमुक्तं 4 बिन्दवः पतन्ति मध्यमायां वृत्तौ तत्र 12 बिन्दवः पतन्ति एवमेव तत्र विलम्बितायां वृत्तौ 16 बिन्दवः पतन्ति। अतएव उच्यते ये हि द्रुतायां वृत्तौ वर्णाः त्रिभागाः अधिकाः अर्थात् द्रुतायां वृत्तौ त्रिभागाः अधिकाः मध्यमायां भवन्ति। ये मध्यमायां ये वर्णाः सन्ति त्रिभागाः अधिकाः विलम्बितायां भवन्ति। तो तेषां सर्वेषां वृत्तिभेदात् तत्र कालभेदः कश्चन भवति। यद्यपि वृत्तिभेदादपि तत्र मात्रिका स्थितिः तथैव भवति किन्तु उच्चारण विषये यत्तेषाम् अधिकः कालः उपस्थितः अ एवं रूपेण तत्र वृत्ति विषये उच्चारणं भवति। तथा तत्र वृत्ति विषये तासां वृत्तीनां वियोगिता अपि कथिता वर्तते। तद् विषये तत्र तपरकरणात् एतत् सिद्धं भवति। अर्थात् तत्र तासामेव ग्रहणं तासु वृत्तिषु तत्र तपरकरणसामर्थ्यात् तत्र कश्चन दोषः न भवति इत्युक्तम्। अतएव तत्र वार्तिककारः कथयति द्रुतादिषु चोक्तम्। अर्थात् द्रुतादि विषये तत्र समाधानं दत्तं वर्तते। किं दत्तं वर्तते किमुक्तम् असिद्धं त्वस्थिता वर्णाः वक्तुश्चिराचिरवचनात् वृत्तयः विशिष्यन्ते। तात्पर्यं वर्तते तत्र सर्वासु वृत्तिषु ह्रस्वः एकमात्रिकः एव भवति एवं दीर्घः अपि द्विमात्रिकः एव प्लुतः अपि त्रिमात्रिकः एव किन्तु उच्चारणं तेषां तद्भिन्नेन भवति। तेषां तथा तत्र संज्ञाविषये भेदः न भवति। अतः एते सर्वे वर्णाः वृत्तिषु अपि व्यवस्थिताः एव सन्ति। वक्तुः तत्र कदाचित् चिरयोगः भवति तदा विलम्बिता वृत्तिः भवति। यदा अचिरयोगः भवति तदा द्रुता वृत्तिः भवति। यदा चिरयोगः भवति तदा मध्यमा वृत्तिः भवति। एवं कश्चन तत्र विचारः नूतनः भवति। तत्र प्रश्नः भवति भवतु नाम अधुना तपर करणे तस्य समाधानं भवता दत्तं वर्तते। तर्हि तपनिर्देशः कर्तव्यः वा? अर्थात् उदूकालो झ्रस्व दीर्घ प्लुतः एवं रूपेण सूत्रस्य स्वरूपं स्यात् वा अथवा न वा करणीयम्?
भाष्यकार समाधानाति न कर्तव्य अर्थात तपप्रकरणस्य आवश्यकता नास्ति तर्हि तत्र वारणं तस्य दोषस्य कथं स्यात् तत्र उच्यते इह कालग्रहणं क्रियते अर्थात उकार इति कारणं वर्तते यावच्च तपप्रकरणं तावच्च कालग्रहणम् अर्थात तपप्रकरणेन यस्य दोषस्य समाधानं भवति तस्य दोषस्य समाधानं कालग्रहणेनापि भवितुमर्हति कालग्रहणं तत्र कृतं वर्तते अतः तपप्रकरणस्य आवश्यकता नास्ति प्रत्येकं च कालशब्दः परिसमाप्यते चेत् कश्चन कथयेत् अत्र कालशब्दः तु द्विमात्रिकेन उकारेण सम्बद्धः वर्तते एकमात्रिकेण उकारेण त्रिमात्रिकेन ऊकारेण वा सम्बद्धः नास्ति तर्हि कथं तथा बोधः भवितुमर्हति एतस्य विषये ह्यस्तने अस्माभिः प्रतिपादितम् आसीत् यत्र अत्र द्वन्द्वसमासः ऊश्च उश्च ऊश्च ऊश्च इति वा अनन्तरं तत्र कालशब्देन षष्ठी समासः वर्तते वाम काल इति ऊकालः तो द्वन्द्वान्ते च श्रूयमाणं पदं प्रत्येकमपि सम्बध्यते इति कश्चन नियमः वर्तते अत्र द्वन्द्वः अत्र ऊ इति त्रयाणामपि उकाराणाम् अनन्तरं कालशब्दः वर्तते तस्य प्रत्येकेन सह तत्र सम्बन्धः भविष्यति तेन ऊकालः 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 एवं रूपेण तस्य स्वरूपं भविष्यति एवं कथयति प्रत्येकं च कालशब्दः परिसमाप्यते द्वन्द्वान्ते श्रूयमाणपदं प्रत्येकं सम्बध्यते इति नियमस्य सत्त्वात् इति एकं समाधानम् अपरमपि समाधानं किञ्चित् वर्तते अथवा एकसंज्ञाधिकारोऽयं योगः कर्तव्यः तत्र एका संज्ञा भविष्यति या परा अनवकाशा च एवं ही दीर्घप्लुतयोः पूर्वसंज्ञा न भविष्यति अर्थात अत्र ह्रस्वादि संज्ञा विषये तत्र एक संज्ञाधिकारः निर्णेतव्यः इत्थमपि कश्चन वक्तुमर्हेत् एक संज्ञाधिकारः कर्तव्यः इति किमपि वाक्यं नास्ति तर्हि कथम् एक संज्ञाधिकारं भवितुमर्हेत् अधिकारः भवितुमर्हेत् एतस्मिन् विषये उच्यते तत्र व्याख्यानतो विशेष प्रतिपत्तिर्निस्सन्देहादलक्षणम् इति काचन परिभाषा वर्तते यत्र संदेहः तत्र व्याख्यानेन तस्य संदेहस्य निवृत्तिः करणीया अत्रापि यदा संदेहः एका संज्ञा वा स्यात् अनेकाः संज्ञा वा भवितुमर्हन्ति इति कृत्वा अत्र तथा व्याख्यानं क्रियते यदस्मिन् योगे योगे नाम तस्मिन् सूत्रे एक संज्ञाधिकारः इति व्याख्यायते तदा एकमात्रिकस्य तर्हि पूर्वं का संज्ञा भवेत् तत्र क्रमः अपि अपेक्षते अथ च या परा नवकाशा तो प्रथमा संज्ञा का ह्रस्व संज्ञा तर्हि एकमात्रिकस्य अचः तत्र ह्रस्व संज्ञा भवेत् अनया रीत्या ह्रस्व संज्ञा तत्र सावकाशा जायते अनन्तरं द्विमात्रिकस्य दीर्घसंज्ञा भवति क्रमप्राप्तत्वात् तत्र ह्रस्वसंज्ञा न भवितुमर्हति सावकाशत्वात् तेन दीर्घसंज्ञा सिद्ध्यति अनन्तरं त्रिमात्रिकस्य प्लुति इति संज्ञा भवति तस्य तत्र दीर्घसंज्ञा ह्रस्वसंज्ञा न भवितुमर्हति कथं ह्रस्वसंज्ञापि प्राप्तावकाशा दीर्घसंज्ञा प्राप्तावकाशा अत्र अनवकाशा संज्ञा वर्तते सा प्लुसंज्ञा भविष्यति एवं दीर्घप्लुतयोः ह्रस्वसंज्ञा न कदाचित् भवितुमर्हति एतत् समाधानं दत्तं वर्तते तृतीयमपि समाधानम् एतस्मिन् विषये वर्तते किञ्च तत् अत्र उच्यते स्वरूपं शब्दस्य शब्दसंज्ञा इत्ययं योगः प्रत्याख्यायते अर्थात अयं योगः इति सूत्रम् अत्र न स्वीक्रियते तत्र यदेतद् अशब्दसंज्ञा इति यया विभक्त्या निर्दिश्यमानम् अर्थवत् भवति तया निर्दिष्टम् उत्तरत्र अनुवर्तिष्यते
अर्थात यया विभक्त्या निर्दिश्यमानम अर्थवत् भवति तया निर्दिष्टम उत्तरत्र अनुवर्तिष्यते। तो अत्र स्वरूपम शब्दस्य शब्द संज्ञा इति घटकम यत् अशब्द संज्ञा इति पदम तस्य ग्रहणम अणुति सवर्णस्य प्रत्यय इति सूत्रे क्रियते। तेन किम् आगमिष्यति अणुति सवर्णस्य च प्रत्ययः अशब्द संज्ञायाम् अर्थात अशब्द संज्ञायां विषये अविधीयमानः यः अण् उदित्य सवर्णस्य संज्ञा भवति। तेन याः संज्ञाः शब्द संज्ञाः वर्तन्ते तासां ग्रहणम् एतस्मिन् विषये न भविष्यति। अतः अत्रापि तत्र निर्दिश्यमानः यत्र एकमात्रिकः भवति तस्य ह्रस्व इति संज्ञा, द्विमात्रिका तस्य दीर्घ इति संज्ञा, निर्दिश्यमानः यः त्रिमात्रिका तस्य प्लुत संज्ञा भविष्यति। अत्र परस्पर ह्रस्व संज्ञा दीर्घ प्लुतयोः न भवितुमर्हति इति तृतीयं समाधानं। चतुर्थं समाधानं वर्तते अथवा ह्रस्व संज्ञा वचन सामर्थ्यात् दीर्घ प्लुतयोः पूर्व संज्ञा न भविष्यति। ह्रस्व संज्ञा वचन समासः अत्र त्रयाणां चेद ह्रस्व संज्ञा तदा ह्रस्व प्रदेशु त्रयः संज्ञिनः उपतिष्ठन्ते। तत्र आन्तरतम आदेश विधाने ह्रस्व संज्ञा विधानम् अनर्थकमेव स्यात्। यथा तत्र ह्रस्व नपुंसके प्रातिपदिकस्य इति ह्रस्वः भवति श्रीपम् इत्यादि स्थलेषु। तत्र श्रीपा इति शब्दः श्रीं पाति इति श्रीपा। एतस्मिन् स्थले यदा नपुंसकलिङ्गः भवति तदा ह्रस्व नपुंसके प्रातिपदिकः ह्रस्वः भवति चेत् ह्रस्वपदेन त्रयाणाम् उपस्थितिः स्यात् तर्हि ह्रस्व विधानमेव व्यर्थं स्यात्। तो ह्रस्व विधान सामर्थ्यात् दीर्घप्लुतयोः ह्रस्व संज्ञा न भविष्यति एवं वक्तुं शक्यते। एतस्मिन् समाधाने भाष्यकारः तत्र आक्षेपति ननु चेदं प्रयोजनं स्यात् संज्ञया विधाने नियमं वक्ष्यामि इति ह्रस्व संज्ञया यदुच्यते तत् अचस्थाने यथा स्यात् इति। अर्थात ह्रस्व प्रदेशेषु अधिग्रहणे तु अचश्च इति नियमाभावात् हलामपि आदेशः प्राप्नोति तर्हि हलां सह ह्रस्व संज्ञा न भवेत्। एवमेव तत्र तदर्थम् अत्र एतस्य समाधानं भवितुमर्हति। यथा प्रत्यक्ष इति तो प्रत्यक्ष अत्र ककार शकार संयोगः वर्तते चेत् तस्य ह्रस्व संज्ञा स्यात् तर्हि अत्र ह्रस्वस्य पित् कृत्युके दिने तुगागमस्य सम्प्राप्तिः स्यात्। अतः तस्य बाधनार्थम् अत्र अयं नियमः कृते संज्ञा विधाने नियमं वक्ष्यामि इति ह्रस्व संज्ञा यदुच्यते तद् अचस्थाने यथा स्यात् फलः स्थाने न स्यात् एतदर्थम् एतस्य समाधानं भवितुमर्हति। अतः भवता यत् ह्रस्ववचन सामर्थ्यात् दीर्घप्लुतपूर्व संज्ञा न भविष्यति इति यत् कथनं भवता वर्तते तत् समीचीनं नास्ति इति आक्षेपति भाष्यकारः। एतस्य समाधानं तत्र भाष्यकारः स्वयमेव ददाति स्यादेतत् प्रयोजनं यदि किञ्चित् कराणि ह्रस्वशासनानि स्युः। तात्पर्यं किमस्ति अर्थात ह्रस्वादेश विधानेन किंचित तत्र विलक्षणं न भवति। किंचित कराणि अर्थात किंचित विशेष कराणि ह्रस्व शासनानि अर्थात ह्रस्वादेश विधानान् विधायकानि किमपि तत्र नूतनं न कुर्वन्ति। न चास्ति कश्चित् ह्रस्व विधाने विशेषः भवति यतोहि अत्र मात्रिकस्थाने मात्रिकस्य द्विमात्रिकस्थाने द्विमात्रिकस्यैव विधानं भवति। अत्र कश्चन तत्र अन्तर्तमादेव भवति। ह्रस्वः कस्य भवति द्विमात्रिकस्य एकमात्रिकस्य। दीर्घः कस्य भवति त्रिमात्रिकस्य।
अंतरतम नियमात् तत्र ह्रस्व विधानम तत्र मात्रिक स्थाने मात्रिकस्य द्विमात्रिक स्थाने द्विमात्रिकस्य एवं त्रिमात्रिक स्थाने त्रिमात्रिकस्य भवति। यतः यतस्तु खलु यावद् अधिग्रहणं तावत् ह्रस्व ग्रहणम् अतो अकिंचित कराणि ह्रस्व शासनम्। तो यावत् अर्थात एक मात्रिकम यद अधिग्रहणम यत्र वर्तते तत्र ह्रस्व इति संज्ञा भवति। एवं द्विमात्रिकम यत्र अधिग्रहणम वर्तते तस्य दीर्घ इति संज्ञा, त्रिमात्रिकम यत्र अधिग्रहणम वर्तते तस्य प्लुति संज्ञा भवति। तेन ह्रस्व शासनानि अकिंचित कराणि अर्थात किंचित विशेष कराणि न भवन्ति। फलतः अत्र ह्रस्व विधिनि सामर्थ्यात् तथा वक्तुं शक्यते इति समाधानम् अत्र जातम्। भाष्यकारः एतस्मिन् विषये पुनः तत्र प्रामाणिकं समाधानं प्रस्तौति। सः कथयति यथा ह्रस्वादेश विधायकानि सूत्राणि सन्ति। एच ह्रस्वादेशे इति सूत्रम् अग्रे आगमिष्यति। तत्र एतत् सूत्रं चेत् न भवेत् तर्हि अनुच्यमाने एतस्मिन् त्रिह्रस्वप्रदेशेषु एचः इक् भवति इति वक्तव्यम्। ह्रस्वप्रदेशाः त्रयः के सन्ति? तत्र ह्रस्वनपुंसके प्रातिपदिकस्य णौ-चङ्गुब्धाय ह्रस्वः अथ च ह्रस्वः इति सूत्रं भिन्नतया वर्तते। एतानि त्रीणि सूत्राणि ह्रस्व विधायकानि सन्ति। एतेषां सूत्राणां तत्र नियामकं वर्तते एति ह्रस्वादेशे इति सूत्रम्। सः कथयति एचः स्थाने इक एव ह्रस्वादेशः भवति। तेन ह्रस्वनपुंसके प्रातिपदिकस्य इति सूत्रेणापि एचः इक् भवति ह्रस्व। णौ-चङ्गुब्धाय ह्रस्व तत्रापि एचः इक् भवति ह्रस्व। ह्रस्वः इति सूत्रेणापि तत्र एचः इक् एव भवति। अत्र प्रश्नः भवति चेत् ह्रस्व संज्ञा न स्यात् तर्हि ह्रस्वादेशः कथं कर्तुम् अर्हेत्? ततश्च ह्रस्वविधि प्रदेशेषु अत्र किं स्यात्? यतो हि एचः इग् इति वक्तव्यं तद्गुरु भवति। तर्हि लाघव प्रदर्शनाय एव संज्ञाकरणं क्रियते। अतएव कथ्यं वर्तते लघ्वर्थं हि संज्ञाकरणम्। संज्ञास्वरूपं कीदृशं भवेति? संज्ञा च नाम यतो न लघीया। संज्ञायाः स्वरूपं तत्र लघु भवति अयमेव नियमः। यतो हि लघ्वर्थं संज्ञाकरणं भवति। लघीयश्च त्रिह्रस्वप्रदेशेषु त्रिषु ह्रस्वप्रदेशेषु एचः इक् भवति। ह्रस्वप्रदेशेषु ह्रस्वविधायक प्रदेशेषु अर्थात् सूत्रेषु। अतः न पुनः संज्ञाकरणम्। त्रिह्रस्वप्रदेशेषु एचः इक् भवति इति षड् ग्रहणानि भवन्ति। यदा ह्रस्वप्रदेशेषु एचः इक् भवति तदा षड् ग्रहणानि भवन्ति। षड् ग्रहणानि एतस्य तात्पर्यम् अस्ति यत् अत्र एतेषां तत्र यत्र अन्यत्रापि यथा ह्रस्वविधानं वर्तते तेषां समेषां तादृशं ग्रहणम् अपेक्षते। संज्ञाकरणे पुनः अष्टौ ह्रस्व संज्ञा वक्तव्या भवति। तो त्रिह्रस्वप्रदेशेषु ह्रस्वग्रहणं कर्तव्यं। ह्रस्वः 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 अर्थात तत्र ह्रस्वनपुंसके प्रातिपदिकस्य इत्यत्र एचः इक् ह्रस्वः भवति।
णौचंग विधाय ह्रस्व इत्यत्रापि एचः इक ह्रस्वः भवति। एवमेव ह्रस्व इति सूत्रेपि एचः इग ह्रस्वः भवति। एवं रूपेण ह्रस्व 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 इति तत्र गृहीतं भवति। तो इत्थं स्वयमेवं लघीयस्य न्यायेन सिद्धे सति यद्गरीयांसं यत्नम् आरभ्यते तस्य एतत् प्रयोजनं दीर्घप्रत्ययो पूर्वसंज्ञा भवति। एवं रूपेण यद्यपि समाधानं भवितुमर्हति तत्र लघुना न्याये न्यासेनापि तथापि यत् अत्र दीर्घं यत्नं करोति उकारो झ्रस्य दीर्घ प्लुतः इति रूपम् तेन इत्थमेव समाहितं भवति यत् ह्रस्व संज्ञा द्विमात्रिकस्य त्रिमात्रिकस्य न भवति। इत्थं शोभनः विचारः भगवता भाष्यकारेण उकालो झ्रस्य दीर्घ प्लुतः इति सूत्रे तत्र कृतं वर्तते। अधुना अचश्च इति सूत्रम्। अचश्च इति सूत्र विषये तावत् विचारितं वर्तते। यथा सिद्धान्तकौमुद्याम् एतत् सूत्रं सिद्धान्तकौमुद्यां परिभाषा प्रकरणे तत्र समाहितं वर्तते। तत्रोक्तमस्ति यत् ह्रस्व दीर्घ प्लुत शब्दैः यत्र विधीयते तत्र अचः इति षष्ठ्यन्तं पदम् उपतिष्ठते। एवं रूपेण तस्य व्याख्यानं तत्र कृतं वर्तते। काशिकायामपि एतस्मिन् विषये विचारितमस्ति यत् ह्रस्व दीर्घ प्लुताः स्वसंज्ञया शिष्यमाणाः अच एव स्थाने वेदितव्याः। अर्थात यदा ह्रस्व विधानं भवति दीर्घ विधानं भवति प्लुत विधानं भवति ह्रस्व दीर्घ प्लुत शब्दैः तत्र शिष्यमाणाः अचः एव स्थाने वेदितव्यः। अर्थात अचः स्थाने एव ह्रस्वः भवति दीर्घः भवति प्लुतः भवति। अर्थात ह्रस्व अचः स्थाने भवति। अत्र यथा ह्रस्व नपुंसके प्रातिपदिकस्य अत्र रै शब्द अति रि इत्यत्र नौ शब्द अति नौ इत्यत्र उपगौ इत्यत्र एतत्र ह्रस्वे सति अति रि अति नु उपगु इति भवति। एवं भूतः विचारः तत्र समायातः वर्तते। भाष्यकारः एतस्मिन् सूत्रेपि विचारयति कथयति किम अयम् अन्त्यशेषः आहोषित अलोन्त्यापवादः। अर्थात इदं सूत्रं यद् वर्तते तर्हि अलोन्त्यस्य इति सूत्रस्य तत्र अवयवत्वेन स्वीक्रियते। यत्र अलोन्त्यस्य इति सूत्रं प्रवर्तते तत्र अचश्च इति सूत्रं प्रवर्तते। अथवा अलोन्त्यस्य इति सूत्रं प्रवाद्य अपवादत्वेन एतत् सूत्रं प्रवर्तते। अर्थात यदा ह्रस्व विधानं भवति दीर्घ विधानं भवति प्लुत विधानं तत्र अलोन्त्यस्य इति सूत्रं प्रवर्तते। यथा ह्रस्व नपुंसके प्रातिपदिकस्य ह्रस्व भवति नपुंसकलिङ्गे ह्रस्व कुत्र स्यात् तर्हि अलोन्त्यस्य सूत्रम् उपतिष्ठते। अन्त्यस्य स्थाने ह्रस्व भवति स च ह्रस्व अच स्थाने भवति। एवं रीत्या अलोन्त्यस्य इत्यस्य शेषः भवति इति अलोन्त्यशेषः इत्यस्य तात्पर्यम्। अपि च यदा तत्र अलोन्त्यस्य इति सूत्रं तत्र प्राप्नोति तत्सूत्रं प्रवाद्य एतत् सूत्रं तत्र प्रवर्तते। तस्मिन् तत्र एचः स्थाने अत्र इग रूपं ह्रस्व विधानं विदधाति। यथा अति रै इत्यत्र रै इत्यस्थाने इ तत्र आदृशं विदधाति। रायम् अतिक्रान्तः अतिक्रान्तं यत् कुलं
तत्कुलम अति रि एवमेव नावम अतिक्रांतम यत्कुलम तत् अति नौ ह्रस्वे सति अति नु इति भवति। तो एवं एतस्मिन् विचारे तत्र यः ह्रस्व विधानं भवति अलोन्त्यसु इति सूत्रम् अपवाद प्रवाद्य इति भवति। प्रश्नः एव तादृशः उपतिष्ठते अत्र कथं वा अयं तच्छेषः स्यात् कथं वा तदपवादः इति प्रश्नः भवति। एतस्मिन् विषये तत्र भाष्यकारः एव समादधाति यत् यद्येकं वाक्यं तच्चेदं च अलोन्त्यस्य विधयः भवन्ति अचः ह्रस्व दीर्घ प्लुतः अन्त्यस्य अत्र एवं वर्तते स्वरूपम् यत् अलोन्त्यस्य विधयः भवन्ति अर्थात ये विधयः सन्ति ते अलोन्त्यस्य विधयः भवन्ति अलोन्त्यस्य विधयः भवन्ति अचः ह्रस्व दीर्घ प्लुताः अन्त्यस्य तथा अयं तच्छेषः अलोन्त्यस्य विधयः भवन्ति अचः ह्रस्व दीर्घ प्लुताः अन्त्यस्य एवं रूपं यदा वाक्यं स्वीक्रियते तदा अत्र तच्छेष पक्षः सः शेषः अवयवः यस्य तच्छेषः यदा अथ नाना वाक्यं अलोन्त्यस्य विधयः भवन्ति अचः ह्रस्व दीर्घ प्लुताः अन्त्यस्य अनन्त्यस्य च एवं वाक्यद्वयम् तदा अत्र प्रथमं यद् वाक्यं तद्भिन्नं द्वितीयं वाक्यं तद्भिन्नम् अत्र नाना वाक्यम् अलोन्त्यस्य विधयो भवन्ति इति कृत्वा एतस्य अबाधत्वात् बाधकं भवति अचो ह्रस्व दीर्घ प्लुतः अन्त्यस्य अनन्त्यस्य च तदा अयम् अलोन्त्यस्य अपवादः भवति अचश्च इति सूत्रम् एवं रूपेण विचारः। अत्र प्रश्नः भवति कः पक्षः तत्र श्रेष्ठः वर्तते तच्छेष पक्षः अपवाद पक्षो भाष्यकारः कहति कश्चात्र विशेषः तत्र वार्तिककारस्य वार्तिकं भवति ह्रस्वादि विधिरन्त्यस्य रलोन्त्यस्य इति चेत् वचि प्रच्छि शमादि प्रवृत्ति हानि गमि दीर्घे श्वज ग्रहणम अर्थात ह्रस्व विधिरलोन्त्यस्य इति चेत् अर्थात यदा अत्र तच्छेष पक्षः स्वीक्रियते ह्रस्वादि विधिरलन्त्यस्य एवं रूपेण तच्छेष पक्षे स्वरूपं जायते तदा वचि धातु प्रच्छ धातु शमादि जो समादयः अष्टधातवः एवं हन धातु गम धातु एतेषु दीर्घेषु अजग्रहणं यथा दीर्घ विधाने अजग्रहणं करणीयं भवति यथा वच प्रच्छोर दीर्घः अत्र वर्तते अचः इति वक्तव्यम् कथम् अनन्त्यत्वाद्धि न प्राप्नोति यतो हि अत्र यत्र दीर्घः करणीयः वच धातोः प्रच्छ धातोः तर्हि अत्र अलोन्त्यस्य चेत् उच्यते तर्हि अत्र अन्ते चकारः वर्तते छकारः वर्तते अस्तु मध्ये वर्तते तर्हि एतत्सूत्रस्य प्रवृत्तिरेव तथा न भवितुमर्हति तेन अचः इति ग्रहणं क्रियते तदा अत्र अचः स्थाने स दीर्घः स्यात् येन वचित्र वाघटकस्य अकारस्य पृच्छित्र ऋघटकस्य ऋकारस्य अत्र विधानं स्यात् अतः अचः इति वक्तव्यम् शमादीनां दीर्घः तत्रापि अचः इति वक्तव्यम् यतो हि शमादिषु अत्रापि तत्र अन्ते हल वर्तते न तु अचि तर्हि विधानमेव न भवितुमर्हति
अनन्त्यात् भिन्न प्राप्नोति। एवं हानिगम्योर दीर्घा यथा हन धातोः गम धातोः यत्र दीर्घा कहते उपदा दीर्घा यथा भवति तदापि अचः इति वक्तव्यम्। अत्रापि तत्र अन्ते अच नास्ति तर्हि एतत् सूत्रस्य प्रवृत्तिरेव भवितुमर्हति। एवं अयं दोषः तच्छः पक्षे आगच्छति। तदा उच्यते भवतु नाम एतेषु दोषेषु सत्सु अयं पक्षः एव त्यज्यते। अस्तु तावत् अपवादपक्षः अस्तु तर्हि तदपवादः। तर्हि तदवादविषयेऽपि दोषं ददाति वार्तिककारः। अचश्चेत् नपुंसक ह्रस्वाकृत सार्वधातुक नामि दीर्घे श्वनन्त्य प्रतिषेधः। अर्थात यदा तत्र अपवाद पक्ष स्वीक्रियते तर्हि नपुंसक ह्रस्व अकृत सर्वधातुकयोः नामि दीर्घेषु अर्थात ह्रस्व नपुंसके प्रातिपदिकस्य अकृत सार्वधातुकयोः नामि एतैः सूत्रैः यत्र दीर्घ विधानं भवति ह्रस्व विधानं भवति तर्हि अनन्तस्य तत्र न स्यात्। अनन्तस्य प्रतिषेधः तत्र वक्तव्यः। यथा ह्रस्व नपुंसके प्रातिपदिकस्य इति सूत्रं तत्र ह्रस्वादेशं करोति। तेन ह्रस्वादेश विधाने सति रायम् अतिक्रान्तः अतिरि नावम् अतिक्रान्तः अतिनु अत्र तु अन्ते ह्रस्व भवति किन्तु शोभना वाक् यस्य कुलस्य तत् सुवाक् अत्रापि वाघटकस्य आकारस्य ह्रस्वस्य अनन्तस्य न भवेत् अन्तस्य स्यात्। एतदर्थम् एतत् सूत्रम् अत्र अनन्तस्य इति करणीयं भवति। एवमेव अकृत् सार्वधातुकयोः दीर्घः चीयते सूयते अत्र भवति। तत्र यकारादौ सार्वधातुके परे तेन चीत्यत्र भवति सु इति भवति। एवमेव छिद्यते भिद्यते अत्र प्राप्नुयात् दीर्घः येन छीद्यते भीद्यते इति स्यात्। तदर्थम् अनन्त्यस्य अर्थात् अन्त्यस्य न भवति। एवं रूपेण किञ्चित् वाक्यं तत्र योजनीयम्। तत्र एवमेव नामि इति सूत्रे यदा अत्र अग्नीनां वायूनाम् अत्र दीर्घः भवति नामि इति सूत्रे तथैव षण्णाम् इत्यत्रापि स्यात्। यतोहि अत्रापि अच वर्तते तत्रापि दीर्घः स्यात् नाम इति परे वर्तते एव। तर्हि अनन्त्यस्य न स्यात्। एतदर्थं तत्र अनन्त्यस्य इति करणीयम्। फलतः अत्रापि कश्चन दोषः वर्तते एव। एतद्विषये तत्र भाष्यकारः एतस्य आक्षेपविषये कथयति नैष दोषः नोपधाय इत्येतत् नियमार्थं भविष्यति। अत्र नोपधाय इति सूत्रणान्त शुद्धायाः दीर्घस्य तत्र निषेधं करोति। तत्र अयं नियमः करिष्यति तेन अत्र न भवति। अयं च नियमः प्रकृत्यस्यैव एष नियमः क्रियते। प्रश्नः भवति किञ्च प्रकृतं तदा उच्यते नामि इति। तेन भवेत् इह नियमात् न स्यात् शरणम्। एवमेव अन्यते तन्यते इत्यत्रापि दोषः स्यात्। तो अथापि एवं नियमः क्रियते नोपधायाः नाम्येवेति। तेन यत्र नान्तोपधस्य नान्तोपधाव यत्र भवति तत्र नाम विषये एव स्यात् अन्यते तन्यते इत्यस्य विषये न स्यात्। तदा उच्यते शरणाम् इत्यत्र पुनः प्राप्ति भविष्यति।
तदा उच्यते उभयतो यम नियमः स्यात् नोपधाया एव नाम एव, अर्थात नाम्येव नोपधाया एवं रूपेण तत्र नोपधाया एव नाम, एकः अयं नियमः अपरश्च नाम्येव नोपधाया एवं नियमद्वयमत्र परिकल्प्यते। तदा उच्यते अत्र भिद्यते छिद्यते सुवाक् अत्र प्राप्ति भविष्यति। अत्र अकृ सर्वधातुको दीर्घा इति सूत्रेण तस्य नियमनं कथं स्यात्। तदा उच्यते एवं तर्हि ह्रस्वो दीर्घः प्लुत इति यत्र भूयात् अचः इत्येतत् तत्र उपस्थितं दृष्टम्। अर्थात ह्रस्व शब्देन दीर्घ शब्देन प्लुत शब्देन यत्र विधानस्य कथनं भवति। ह्रस्वः दीर्घः प्लुतः इति यत्र ब्रूयात्, अर्थात एतत् शब्दैः यत्र एतेषां विधानं जायते तत्र अचः इत्येतत् तत्र उपस्थितं द्रष्टव्यम्, अर्थात अचः स्थाने भवति। तदा प्रश्नः एव न कुत्रापि भवति। अतएव सिद्धान्तकौमुद्यां तत्र वृत्तौ लिखितं वर्तते ह्रस्व दीर्घ शब्दैः यत्राज विधीयते तत्र अचः इति षष्ठ्यन्तं पदम् उपतिष्ठते। अत्र अचः इति पदस्य उपस्थितिर्भवति। अनेन किम् आयाति, किं कृतं भवति इति प्रश्नः। अत्र उच्यते द्वितीया षष्ठीर् प्रादुर्भाव्यते। कुत्रापि द्वितीया भवति, कुत्रापि षष्ठी भवति। तत्र कुत्र द्वितीया भवति, कुत्र षष्ठी भवति। अत्र उच्यते तत्र कामचारः, अर्थात् स्वेच्छा वर्तते। यादृशी विभक्तिः तत्र आवश्यकी भवति कार्यविधाने तादृशी विभक्ति तत्र स्वीक्रियते। गृह्यमाणेन वा अचं विशेषयितुम् अचा वा गृह्यमाणम्। कदाचित् गृह्यमाणेन तत्र अचं विशेषयितुम् उचितं भवति, कदाचित् अचा वा गृह्यमाणं विशेषयितुम् उचितं भवति। यतो हि सर्वत्र स्वेच्छा वर्तते शास्त्र कार्य सिद्धे तथा विधानमुचितं भवति। तदा इह तावत् वा वचि पृच्छ शामादि प्रभृति हानि गम दीर्घेषु गृह्यमाणेन अचं विशेषेषम्। अत्र गृह्यमाणेन अर्थात एतेषां धातूनां यः अच् तस्य ह्रस्वादिकार्यं दीर्घादिकार्यं भवति। एतेषां दीर्घा भवति अचः इति एवं नियमः भवति। इह इदानीं ह्रस्वो नपुंसके प्रातिपदिकस्य अग्रे सार्वधातुकायोः नामि एतेषां तत्र गृह्यम् अचा गृह्यमाणं विशेषयिष्यामि। नपुंसकस्य ह्रस्वा भवति अचः अन्त्यस्य, अकृ सार्वधातुको दीर्घा भवति अचः अन्त्यस्य, नामि दीर्घा भवति अचः अन्त्यस्य। एवं रूपेण एतस्य तत्र विचारः करणीयः भवति। तत्र प्रश्नः भवति भवतु नाम, किन्तु केचन एवं भूताः शब्दाः तस्य विधानं कथं करणीयम्। यदा दिव औत् औत् अपि तथैव अत्र सावनन्तयोः इत्यनेन तत्र यदादीनाम् इत्यनेन अत्वं भवति। तो अत्वम् इत्यत्र ह्रस्वः, पन्थानम् इत्यत्र दीर्घः आकारस्य विधानं भवति, औत् इत्यत्रापि दीर्घस्य विधानं भवति। एतेषां किं स्वरूपं स्यात्। अत्र उच्यते संज्ञया विधाने नियमः, अर्थात संज्ञया ये विधीयन्ते तेषु नियमः, ये संज्ञया न विधीयन्ते तेषु नियमः नास्ति। एतत् वाक्यं विधिवाक्यं भवति। तर्हि तत्र प्रश्नः उदेति किम् अयं नियमः सामान्येन वक्तव्यो वा इति धिया भाष्यकारः कथयति। किं वक्तव्यमेतत्, यतो हि वैयाकरणेषु शब्दप्रयोगाः एव अधिकाः भवन्ति इति कृत्वा यत्र कुत्रापि लाघवं
तत्सर्वं लाघवं वैयाकरणेभ्यः रोचते। अस्माद्धेतोः अत्र भाष्यकारः मध्ये मध्ये यदा कमपि नियमं प्रस्तौति तस्मिन् विषये कथयति किं वक्तव्यमेतद्वा तदा उच्यते भगवता भाष्यकारेण नहीं। तर्हि यदा नोच्यते तदा एतस्य विषये यः नियमः अत्र कथितः वर्तते तस्य नियमस्य यत् फलं तत्फलस्य सम्प्राप्तिः कथं स्यात्, कथम् अनुच्यमानं गंस्यते तत्रोच्यते अच इति वर्तते। तत्रैव अभिसम्बन्धः करिष्यते। अचः अज भवति, ह्रस्व दीर्घः प्लुतः इत्येवं भाव्यमानः। अर्थात सर्वत्रापि तत्र अच भवति। यदा ह्रस्वस्य यत्र विधानं, दीर्घस्य विधानं, प्लुतस्य विधानं, तत्र अचः स्थाने एव ह्रस्वः अच दीर्घः अच प्लुतः अच भवति भाव्यमानः। एवं रूपेण अत्र विचारः सञ्जातः। एतस्मिन् सूत्रे अन्योपि भूयान् विचारः यद्यपि वर्तते तथापि एतस्मिन् विषये वयं तत्र अन्यस्मिन् विषये समाधानम् एतस्य सम्यक्तया करिष्यामः। अधुना अत्र विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारत।